कश्मीरायान्तथा राजा त्वया ज्ञेयोऽहरांशज तस्यावज्ञानकर्तव्या सततं भूतिमिच्छता। गोनन्द उवाच कथं सती शची गङ्गा अदितिर्यमुनादितिः सरित्वमिह सम्प्राप्ता या च देवी करीषिणी। बृहदश्व उवाच कदाचित् कश्यपं द्रष्टुं ययुर्देव्यः प्रकीर्तिता तास्तत्र चोदयामास कश्यपो भगवान् ऋषिः। कश्मीरा नाम सुभगो देशो वै निर्मितो मया तन्देशमम्बुदानेन भावयध्वं शुचिस्मितः। अदितिश्च दितिश्चैव शची गङ्गा च निम्नगा एवमस्त्वित्यभाषन्त नोमा च न च करीषिणी। आराधयामास तदा सत्यर्थेन तु शङ्करम् अथोवाच हरो भार्यां कुरु कश्यपभाषितम्। ततो वोच दृशिं देवी स च देशस्तनुर्मम यदा तदा पोत एव किं मया तत्र कारणम्। कश्यप उवाच पिशाचैः सह सम्पर्कस्तत्र नित्यं यदा नृणां तदा तेषां मतिः पापात् सततं नापसर्पटि। अपूज्याः सर्वदेवेषु दुराचारामलैर्वृताः पापं कृतं च यत्क्षेत्रे तन्मे गुरुतरं मतम्। त्वयैव पापं यत् तेषां शमनीयं वरानने। बृहदश्व उवाच इति तथ्यं विदित्वा सा कृपया परयायुता उवाच देवी भर्तारं चारुचन्द्रनिभाननं रसातले नदीरूपं करिष्यामि जगद्गुरो कुरुशूलप्रहारत्वं नीलवेश्मसमीपतः यत्राशील्लाङ्गलं मुखं प्राग्भोगो शैलधारणे। तेन शूलप्रहारेण निष्क्रम्याहं रसातलात् हलमार्गेण यास्यामि यावत् सिन्धुर्महानदः। तथा चक्रे हरो देवस्तथा चक्रे सती शुभा तस्या नाम वितस्तेति कृतवान् शङ्करः स्वयम्। वितस्तिमात्रं गर्तुं तु शूलेन कृतवान् हरः रसातलगता येन निष्क्रान्ता सा सरिद्वरा तस्माद्वितस्तेनेति कर्तुं नामैतस्या स्वयम्भुवा। ततस्तु सर्वदेशेषु जनः शुश्राव पार्थिव सती देवी नदी भूत्वा कश्मीराया विनिर्गता। महापातकसंयुक्तस्तस्यां स्नातुं तदा जनः आजगामभयात् तेषां शूलघातनियोजनात् रसातलं जगामाशु पुनस्तामेव कश्यप। प्रसाद्योन्मञ्जयामास पञ्चहस्तसमीपत पञ्चहस्तस्य नागस्य भवनानातां विनिर्गताम् गव्योतिमात्रमायातां कृतघ्नस्तान्ददर्श वै
सा च दृष्टा कृतघ्नेन त्वन्तर्धानं गता पुनः भूयः कश्यपवाक्येन चोदिता निम्नगोत्तमा तच्चक्रात् क्रोशमात्रे तु प्रददौ दर्शनं तदा निस्त्रस्त्रीगामिना दृष्टा ततो दर्शनमागता भूयः कश्यपवाक्येन नरसिंहाश्रमे शुभा उन्ममज्जनदी विप्रैः स्तूयमाना सहस्रशः।